नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। माया कल्पित मातृता मुख मृषाद्वैत प्रपंचाश्रयः सत्यज्ञान सुखात्मक श्रुतिशिखोत्थाखण्डधी गोचरः मिथ्या बंध विधूननेन परमानंदैकतानात्मकं मोक्षं प्राप्त इव स्वयं विजयते विष्णुर्विकल्पोज्झितः। जडत्व हेतु निरूपणे पूर्वपक्ष ग्रंथः व्याख्यातः। इदानीं सिद्धिकारः सिद्धांतं निरूपयति। इति चेत् मैवं द्वितीय तृतीय पक्षयोः दोषाभावात् इति। किमिदं जडत्वम् अज्ञातृत्वं वा अज्ञानत्वं वा अनात्मत्वं वा इति विकल्पितम्। तत्र अज्ञातृत्वम् इति पक्षस्तु त्यज्यते। अज्ञानत्वम् अनात्मत्वम् इत्येतत् पक्षद्वयमपि स्वीक्रियते। इत्युक्तं द्वितीय तृतीय पक्षयोः दोषाभावात्। तथा हि अज्ञानत्वं जडत्वम् इति पक्षे आत्मनि व्यभिचारो भवति इति पृष्टम्। कथम्? अज्ञानत्वं नाम ज्ञानभिन्नत्वं, ज्ञानत्वं नाम वृत्त्युपरक्तचैतन्यत्वं। तर्हि केवलायां वृत्तौ यथा ज्ञानत्वं नास्ति तथा केवले चैतन्येपि ज्ञानत्वं नास्ति इति कृत्वा मिथ्यात्वाभाववति आत्मचैतन्ये स्वरूपचैतन्ये ज्ञानत्वं नास्ति इति कृत्वा अज्ञानत्वम् आगतम्। अज्ञानत्वरूपः हेतुः आगतः इति कृत्वा व्यभिचारः पृष्टः। तस्य समाधानं वक्तव्यम्। कथं वक्तव्यम् इत्युक्ते केवलस्य चैतन्यस्य ज्ञानत्वम् अस्ति, केवलायाः वृत्तेः ज्ञानत्वं नास्ति, परन्तु केवलस्य चैतन्यस्य ज्ञानत्वम् अस्ति इति रीत्या समाधानं वक्तव्यम्। तदुच्यते अर्थोपलक्षितप्रकाशस्यैव ज्ञानत्वेन मोक्षदशायामपि तदनपायात्। ज्ञानत्वं कस्य इत्युक्ते अर्थविशिष्टप्रकाशस्य वा वृत्तिविशिष्टप्रकाशस्य वा न, किन्तु अर्थोपलक्षितप्रकाशस्य। प्रकाशशब्देन चैतन्यम् उच्यते। अर्थस्य अथवा वृत्तेः तत्र विशेषणत्वेन तस्य विवक्षा न क्रियते, किन्तु उपलक्षणत्वेन विवक्षा क्रियते। उपलक्षणत्वेन विवक्षायां किं प्रयोजनम् इत्युक्ते उपलक्षणस्य अविद्यमानतादशायामपि उपलक्ष्ये व्यावृत्ताकारेण व्यवहारं जनयति उपलक्षणम्। तस्मात् अर्थोपलक्षितप्रकाशस्य ज्ञानत्वेन इत्युक्तम्। मोक्षदशायां यद्यपि अर्थविशिष्टप्रकाशो नास्ति, अर्थस्यैव अभावात्, विषयस्य अभावात्, तथापि अर्थ उपलक्षितप्रकाशस्तु वर्तते। अर्थोपलक्षितप्रकाशो नाम चैतन्यमात्रम् इत्यर्थः। अर्थस्य उपलक्षणविधेयानिवेशेन यत्किञ्चित् प्रकाशे अतिव्याप्तिर्न भवति, कदाचित् अर्थसम्बन्धः अपेक्षते तावदेव। कदाचित् अर्थसम्बन्धो वर्तते संसारदशायां,
अर्थसम्बन्धः अस्ति अनन्तरं नास्ति इति यथा काकस्य कदाचित् गृहेण सम्बद्धस्यापि देवदत्तगृहं प्रति उपलक्षणत्वं काकवद् देवदत्तगृहम् इत्यत्र तथा अर्थस्य कदाचित् चैतन्येन सह सम्बद्धस्यापि उपलक्षणत्वं वर्तते तस्माद् अर्थोपलक्षितप्रकाशस्यैव ज्ञानत्वेन इत्युक्तम् ज्ञानत्वेन मोक्षदशायामपि तदनपायात् मोक्षदशायां यत् शुद्धं चैतन्यम् अस्ति मोक्षदशायां तस्मिन् चैतन्ये अर्थसम्बन्धो नास्ति तथापि तत् चैतन्यं ज्ञानम् इति व्यवहर्तुं शक्यते इति रूपेण समाधानम् उक्तम् अत्र इदमेकं शङ्कितुं शक्यं पूर्वपक्षनिरूपणकाले पूर्वपक्षिणा कथं पृष्टं वृत्त्युपरक्तचैतन्यस्यैव ज्ञानत्वेन इत्युक्तम् इत्युक्ते वृत्तिविशिष्टचैतन्यस्य ज्ञानत्वम् अभिप्रेत्य पूर्वपक्षिणा तथा उक्तम् वृत्तिविशिष्टचैतन्यं खलु ज्ञानं तस्मात् केवला वृत्तिरपि न ज्ञानं केवलं चैतन्यमपि न ज्ञानम् इति पूर्वपक्षिणा उक्तम् तर्हि तदेव सिद्धान्तिना परिष्कर्तव्यं तर्हि वृत्त्युपलक्षितप्रकाशस्यैव ज्ञानत्वादिति लेखनीयमासीत् अर्थोपलक्षित इति किमर्थं लिखितम् वृत्त्युपलक्षितप्रकाशस्यैव ज्ञानत्वात् इति खलु वक्तव्यम् यथा वृत्तिं परित्यज्य अर्थः किमर्थम् आदृतः इत्युक्ते तत्र कारणम् अन्यत् किमपि नास्ति सर्वत्र विषयेषु प्रकाशकाले वृत्तिर्न वर्तते इति मतम् सुखादिस्थले सुखाद्याकार ज्ञानवृत्तिर्नास्ति ज्ञानात्मिका वृत्तिर्नाङ्गीक्रियते इति पक्षेपि योजनीयं खलु तदर्थम् अर्थस्तु सर्वत्र भवति वृत्तिस्तु सर्वत्र नास्ति सर्वस्मिन्नपि पक्षे ज्ञानदशायां सर्वत्र वृत्तिरस्ति इति नास्ति ज्ञानात्मिका वृत्तिः अतिरिक्ता सर्वत्र स्वीकर्तव्या इति नास्ति इति प्रसिद्धं मतं तादृशमतानुसारेणापि अनुगमो भवतु इति कृत्वा अर्थस्तु नियतः अर्थेन सह कदाचित् सम्बन्धं विना ज्ञानत्वव्यवहारो नास्ति वृत्त्या सह सम्बन्धं विनापि ज्ञानत्वव्यवहारो वर्तते इति कृत्वा वृत्तिं परित्यज्य अर्थोपलक्षितप्रकाशस्य ज्ञानत्वम् इति उक्तम् अत्र ज्ञानपदस्य वाच्यार्थकः इति पृष्टे उपलक्षितप्रकाशः इति न वक्तव्यम् वृत्त्युपरक्तचैतन्यमेव ज्ञानम् अथवा अर्थविशिष्टचैतन्यम् अर्थप्रतिबिम्बितचैतन्यमेव ज्ञानम् ज्ञानपदवाच्यार्थः जन्यज्ञानं ज्ञानपदस्य वाच्यार्थः जन्यज्ञानमेव यतोहि लोके ज्ञानं जायमानपदार्थत्वेनैव प्रसिद्धं लोकात् खलु शक्तिग्रहः तर्हि ज्ञानपदस्य कुत्र शक्तिः इति पृष्टे जन्यज्ञाने एव शक्तिः जन्यज्ञानं नाम किं भवति अर्थविशिष्टप्रकाशः अथवा वृत्तिविशिष्टप्रकाशः इत्येव वक्तव्यम् परन्तु अर्थोपलक्षितप्रकाशस्यैव ज्ञानत्वादिति कथनेन किं विवक्षितमस्ति ज्ञानपदवाच्यार्थत्वादिति न ज्ञानपदवाच्यार्थः उपलक्षितप्रकाशो न विशिष्टप्रकाश एव वाच्यार्थः आवरणविरोधि विशिष्टचित् इति किमपि वक्तव्यं तदेव वाच्यार्थः ज्ञा धातु वाच्यार्थः तदेव परन्तु मिथ्यात्वानुमाने हेतुत्वेन निवेश्यमानं ज्ञानभिन्नत्वं तदन्तर्गतं यत् ज्ञानत्वं तत्तु ज्ञानपदवाच्यार्थो न किन्तु एतादृशम् इति इदानीं ज्ञानपदस्य वाच्यार्थकः इति विचारो न अत्र प्रवर्तते ज्ञानपदस्य कः वाच्यार्थः इति विचारो न अज्ञानत्वं जडत्वम् इत्यस्मिन् परिष्कारे हेतुस्वरूपे निवेशनीयं यत् ज्ञानत्वं तत् किम् इति उच्यते तावदेव तत्तु अर्थोपलक्षितप्रकाशत्वम् एवञ्च अर्थोपलक्षितप्रकाशभिन्नत्वं जडत्वम् इति हेतुस्वरूपं पर्यवसितम् अर्थोपलक्षितप्रकाशभिन्नत्वं जडत्वम् इति हेतुस्वरूपं पर्यवसितम् एतद्विषये इतोपि अग्रे चर्चा भविष्यति
इदानीम् अन्येन मार्गेण विचारः क्रियते मूलकारैः। अर्थोपलक्षितप्रकाशस्यैव ज्ञानत्वेन मोक्षदशायामपि तदनपायात् इति लिखितम्। अस्य साक्षात् तात्पर्यं किम्? अर्थस्तु अर्थं विना अपि मोक्षदशायां यः प्रकाशः तस्य ज्ञानत्वं निरूपयितुं शक्यते। मोक्षदशायाम् अर्थो नास्ति, तथापि यत् चैतन्यं पूर्वम् अर्थस्य प्रकाशकम् आसीत् तदेव इदानीमपि अस्ति। चैतन्ये भेदो नास्ति इति कृत्वा तस्य चैतन्यस्य ज्ञानत्वव्यवहारः कर्तुं शक्यते इति। एतत् श्रुत्वा पूर्वपक्षी तदुपरि पृच्छति, न च अभावे सप्रतियोगित्ववत् इच्छाज्ञानादिष्वपि सविषयकत्वस्य स्वाभाविकत्वात् इच्छायामिव ज्ञानेपि तस्य समानसत्ताकत्वम् इति वाच्यम् इति। किमुच्यते? पूर्वपक्षिणां प्रश्नः कः? विषयं विनापि ज्ञानम् इति व्यवहर्तुं शक्यते इति भवता उक्तम् इदानीं। यतोहि अर्थ उपलक्षितप्रकाशस्य ज्ञानत्वं नाम किं भवति? अर्थो नास्ति, तथापि सः प्रकाशः ज्ञानम् इति व्यवहर्तुं शक्यते इति भवता उच्यते खलु? इदम् असङ्गतम्। यतोहि ज्ञानस्य विषयसम्बन्धः स्वाभाविकः। विषयसम्बन्धं विना कश्चित् पदार्थः ज्ञानम् इति व्यवहर्तुं न शक्यते। ज्ञानस्य सविषयकत्वं स्वाभाविकम्। यथा अभावस्य सप्रतियोगिकत्वम्, अभावस्य सप्रतियोगिकत्वं स्वाभाविकं। प्रतियोगिनं विना अभावः अभावः इति वक्तुं न शक्यते। तदेव उच्यते यथा न च अभावे सप्रतियोगित्ववत्, सप्रतियोगित्वं सप्रतियोगिकत्वम्। एवमेव इच्छाज्ञानादिष्वपि, एते सविषयकपदार्थाः खलु इच्छाज्ञानादयः। तर्हि इच्छाज्ञानादिष्वपि सविषयकत्वस्य स्वाभाविकत्वात् इच्छायामिव, इच्छा यथा विषयसम्बन्धं विना न तिष्ठति, इच्छा अस्ति कस्मिन् विषये इति नोच्यते, एवं न भवति। इच्छा नियमेन सविषयिणी, तद्वत् ज्ञानेपि तस्य समानसत्ताकत्वं, समानसत्ताकत्वं कस्य? विषयस्य। समानसत्ताकत्वम् इति कथनं किमर्थम् इत्युक्ते ज्ञानं विषयं विना न भवति इति। समानयोगक्षेमत्वं, ज्ञानं चेत् विषयं विना न भवति इति एवं खलु वक्तव्यम् इति चेत् तथा न इति न च वाच्यम्। तत्र आचार्यः उत्तरं ददाति, ज्ञानस्य हि सविषयकत्वं विषयसम्बन्धः स च न तात्विकः किन्तु आध्यासिकः इति। भवता यदुक्तं तन्न। ज्ञानस्य विषयसम्बन्धः स्वाभाविको न। ज्ञानम् इत्युक्ते प्रकाशकपदार्थः, तस्य विषयेण सह सम्बन्धः लोके तथैव दृश्यते, नास्ति इति न। परन्तु तावता भवता न भ्रमितव्यं। ज्ञानस्य सविषयत्वं नाम विषयसम्बन्धः खलु, सः न तात्विकः, पारमार्थिको न, किन्तु आध्यासिकः इति अस्माकं सिद्धान्तः। तदनुसारेण अयं हेतुः निरूप्यते। अस्माकं सिद्धान्तः इत्येव न, सः समर्थनीयः। किमर्थम् अस्माकं तथा सिद्धान्तः इत्यपि वक्ष्यते अग्रे। स्वाभाविकत्वस्य निरूपयितुमशक्यत्वादेव, स्वाभाविकत्वस्य निरूपयितुमशक्यत्वात् तस्य सूचनं मया पूर्वमेव दत्तं। ज्ञानविषययोः कः सम्बन्धः इति विचार्य सर्वे सम्बन्धाः परीक्ष्य निरस्ताः, आध्यासिकतादात्म्यम् एकमेव वक्तव्यम् इति महता यत्नेन निरूपितमस्ति खलु, तदादाय उच्यते। अतः ज्ञानस्य विषयेण सम्बन्धः तात्विको न निरूपयितुं शक्यते, किन्तु आध्यासिक एव। कुतः? वक्ष्यमाणरीत्या तात्विकसम्बन्धस्य निरूपयितुमशक्यत्वात्। कुत्र वक्ष्यमाणरीत्या? दृग्दृश्यसम्बन्धभङ्गप्रकरणम् अस्ति, दृग्दृश्यसम्बन्धभङ्गः, तत्र अयं विषयः निरूप्यते। तस्मात् निरूप्यमाणरीत्या, वक्ष्यमाणरीत्या ज्ञानस्य विषयेण सह वास्तविकसम्बन्धस्य निरूपयितुमशक्यत्वात् आध्यासिकतादात्म्यमेव वक्तव्यम्। तथा च किमायातं? ज्ञानम् इति यः पदार्थः तत् अधिष्ठानं, तस्मिन् अध्यस्तं विषयं प्रकाशयति ज्ञानम् इति स्थितिः। अध्यस्तस्य अवश्यम्
अधिष्ठानापेक्षया न्यूना सत्ता वक्तव्या। एवञ्च न्यूना सत्ता यदा आयाति तर्हि तं पदार्थं विनापि अधिकसत्ताकं वस्तु तिष्ठति इति खलु अर्थः। पश्यन्तु, वस्तुगत्या अद्वैतिनां मोक्षवादेपि अद्वैतिनां प्रक्रियायां सत्ता त्रैविध्यं प्रकल्प्यते। प्रपञ्चस्य यादृशं स्वरूपं दृश्यम् अस्ति तत् तथा नास्ति इति नोच्यते, परन्तु सत्ता व्यावहारिकसत्ता इत्युच्यते, पारमार्थिकसत्यत्वं नास्ति। तावन्मात्रेण अद्वैतवादः प्रवर्तमानः अस्ति। कश्चित् पृच्छेत् किम् इदं केवलं सत्यत्वं त्रिविधम् इत्युक्त्वा एका परिभाषा कृता तावदेव खलु। प्रपञ्चस्य मिथ्यात्वे समर्थितेपि किं प्रपञ्चः अन्यथा भवति इति नास्ति। प्रपञ्चः यथा दृश्यते तथैव खलु अस्ति। व्यावहारिकत्वे निश्चिते सत्यपि प्रपञ्चस्तु ईदृश एव अस्ति। किं भवता तस्य सत्यत्वं किञ्चित् न्यूनम् इति कल्प्यते। इयमेका कल्पना क्रियते। एतदपेक्षया किं साधितम् अद्वैतसिद्धान्ते? पारमार्थिकसत्यम् एकम् इति कथनमात्रेण को लाभः इति। प्रपञ्चस्तु ईदृश एव अस्ति, तदेवमेव विलीयते इति किमपि नास्ति, एवमेव अस्ति। तर्हि केवलं व्यावहारिकम् इत्युक्त्वा तत्र ब्रह्मणः एकस्यैव पारमार्थिकत्वम् इत्युक्त्वा अद्वैतवादः एवमेव व्यवह्रियते। एतदपेक्षया किम् अस्य सत्तात्रैविध्यकथनस्य केवलं श्रुतेरर्थकथने उपयोगः अस्ति इत्यपेक्षया किम्? एकमेव अद्वितीयम् इति श्रुतिरस्ति, तस्य कश्चन अर्थो वक्तव्यः। अस्तु, पारमार्थिकम् एकमेव इत्येवं स्वीकुर्मः। तर्हि प्रपञ्चस्य का गतिः? प्रपञ्चः एवमेव, किमपि वैलक्षण्यं नास्ति, तस्य सत्ता किञ्चित् न्यूना इत्युच्यते। एतत् किं कथने वैलक्षण्यम् इत्यपेक्षया किं नूतनमस्ति अत्र? अन्तः गत्वा को विशेषः वर्तते इत्युक्ते एवं वक्तव्यम्। तत्र मोक्षवादे अस्य सत्ता न्यूनीकरणस्य प्रयोजनमस्ति। प्रपञ्चस्य सत्ता ब्रह्मसत्तापेक्षया न्यूना इति कथनस्य महत् प्रयोजनमस्ति। आत्मवस्तु चैतन्यं यदस्ति तस्य स्वातन्त्र्येण स्थितिः उपपादनीया चेत् तदितरस्य सर्वस्यापि सत्ता न्यूना अपेक्षते। यदि समसत्ताकं सर्वं तर्हि केवलं मोक्षे कैवल्यम् उपपादयितुं न शक्यते। चैतन्यस्य कैवल्यं केवलभावः अन्यसम्बन्धं विना तिष्ठति इत्येतत् निरूपयितुं न शक्यते। यतोहि समसत्ताकस्य तुल्यं बलमस्ति, सः तत्सम्बन्धं विना कथं तिष्ठेत्? तस्य अवश्यं अत्र कश्चित् प्रसर्गो भवत्येव। यदा तु तस्य सत्ता न्यूनीक्रियते तदा न हि अध्यस्तस्य दोषेण गुणेन वा अधिष्ठानं सम्बध्यते। तत् अधिष्ठानं भाष्यकारैरुक्तरीत्या न हि तत्कृतेन गुणेन दोषेण वा स सम्बध्यते। अधिष्ठानस्य अत्यन्तं निर्मुक्तरूपेण स्थितिः निरूपयितुं शक्यते। इदं निरूपयितुं न शक्यते चेत् मोक्षो न भवति इत्यर्थः। तस्मात् मोक्षवादिभिः सर्वैरपि मोक्षकालीनं यत् स्वरूपं तदधिकसत्ताकं वक्तव्यमेव, अन्यथा तेषामेव पारिभाषिकत्वं स्यात् मोक्षस्य। योगिनां मते अथवा अन्येषां मतेपि कथमस्ति? केवलं मनसः नाशमात्रं। प्रपञ्चस्तु तथैव अस्तु, मनः नश्यति। तर्हि आत्मनः प्रपञ्चस्य च सम्बन्धकरणाय किञ्चित् किमुच्यते? कनेक्टर् इत्युच्यते खलु, तदेव मनः। तत् नष्टं चेत् प्रपञ्चस्तथैव अस्तु अलम् इति मोक्षवादः व्यवस्थापयितुं तैः इष्यते, न शक्यते इति भाष्यकारैः निरूपितमस्ति। विशिष्य ब्रह्मसूत्रभाष्यस्य अन्ते कार्यं बाधिरस्य गत्युपपत्तेः इत्यादि अधिकरणे तस्य मुख्यविचारं त्यक्त्वा अग्रे किञ्चित् निरूपणमस्ति। तत्र एतादृशविषयः उक्तः। केवलं शक्तिमात्रेण अवस्थानं भवतु इत्यादिकं पृष्ट्वा एवं न शक्यते। शक्तिः अस्ति चेत्, योग्यता अस्ति चेत् कदाचित् अवश्यं सम्बन्धो भवत्येव। तत् केनापि वारयितुं न शक्यते। शक्यते कदा? सत्ता न्यूना चेत् शक्यते। तथैव वक्तव्यम् इति अद्वैतवादस्य प्रक्रिया अस्ति। मया प्रसङ्गात् उक्तं तावदेव। प्रकृतमनुसरामः। प्रसङ्गात् इत्युक्ते अयं
विषयः ज्ञातव्यः। यतः ज्ञानस्य विषयस्य च समसत्ताकत्वं नास्ति इति कथनस्य प्रयोजनं किं? ज्ञानं स्वातन्त्र्येण तिष्ठति। ज्ञानं ज्ञानात्मकं वस्तु आत्मस्वरूपं स्वातन्त्र्येण विषयसम्बन्धं विना तिष्ठति इत्येतत् निरूपयितुं शक्यते। तदर्थमेव वक्ष्यमाणरीत्या तात्विकसम्बन्धस्य निरूपयितुमशक्यत्वात् अतो न तस्य स्वाभाविकत्वं। तस्य इत्युक्ते ज्ञानस्य विषयसम्बन्धे सम्बन्धस्य स्वाभाविकत्वं नास्ति। ज्ञाने विषयसम्बन्धस्य स्वाभाविकत्वं नास्ति। न हि शुक्तौ रूप्यं स्वाभाविकम् अध्यस्तत्वादिति। एवञ्च ज्ञानोपाधिकस्यैव सविषयकत्वस्य इच्छादिष्वभ्युपगमात् न सुतरां तत्र तस्य स्वाभाविकत्वम् इति। इच्छायां विषयसम्बन्धः स्वाभाविको वा इत्युक्ते तदपि न इत्युच्यते। इच्छायामपि विषयसम्बन्धो न स्वाभाविकः। यथा इन्द्रियं सविषयकम् इति व्यवहारः अस्ति खलु। चक्षुरिन्द्रियं सविषयकम्। उद्भूतरूपं नयनस्य गोचरः इति कारिकायां वर्तते। नयनस्य गोचरः नयनस्य विषयः इति मुक्तावली कारिकायां। तर्हि इन्द्रियं सविषयकपदार्थो वा? नास्ति। इन्द्रियस्य स्वाभाविकं सविषयकत्वम् इन्द्रियस्य नास्ति। तथापि इन्द्रियं सविषयकम् इति व्यवहारः। किं कृतः अयं व्यवहारः? इन्द्रियजन्यज्ञानस्य सविषयकत्वात् तज्जनकम् इन्द्रियमपि सविषयकम् इति उच्यते खलु। अयं स्वाभाविकः सविषयकत्वव्यवहारो न। तद्वदेव इच्छायाः सविषयकत्वव्यवहारस्तु अस्ति लोके। तार्किकैः स्वाभाविकं सविषयकत्वम् इत्येव उच्यते। परन्तु वेदान्तशास्त्रे किम् उच्यते? इच्छायाः अपि विषयसम्बन्धो न स्वाभाविकः, किन्तु इच्छाजनकस्य ज्ञानस्य सविषयकत्वात् इच्छायाः अपि सविषयकत्वम् इति। इच्छाजनकस्य ज्ञानस्य सविषयकत्वं भवति खलु। ज्ञानं विना इच्छा अवश्यं न भवति। तर्हि स्वजनकज्ञाने सविषयकत्वमस्ति। स्वजनकज्ञाने यो विषयः स एव खलु इच्छायामपि विषयो भवति। तस्मात् स्वजनकज्ञानस्य सविषयकत्वम् आदाय इच्छायां सविषयकत्वव्यवहारः इति वक्तव्यं। तदेव उक्तम्। एवञ्च ज्ञानोपाधिकस्यैव सविषयत्वस्य इच्छादिष्वभ्युपगमात्। एतदर्थमेव मया दृष्टान्तो दत्तः। इन्द्रियस्य सविषयकत्वं कथमुक्तम्? इन्द्रियजन्यज्ञानस्य सविषयकत्वम् आदाय। तुल्यरीत्या इच्छायाः सविषयकत्वं कथम्? इच्छाजनकज्ञानस्य सविषयकत्वम् आदाय इति। तत्र तु जन्यज्ञानस्य आदाय, अत्र जनकम् आदाय, तावानेव भेदः इति। एवञ्च ज्ञानोपाधिकस्यैव सविषयत्वस्य इच्छादिष्वभ्युपगमात् न सुतरां तत्र तस्य स्वाभाविकत्वम्। न चैवं ज्ञानवत् विषयसम्बन्धं विना कदाचित् इच्छायाः सत्त्वापत्तिः इति वाच्यम्। इच्छायाः अपि विषयसम्बन्धः स्वाभाविको यदि न स्यात् तर्हि विषयसम्बन्धं विनापि इच्छा तिष्ठेत्, इच्छा अनुभूयेत। इच्छा स्यात्, काचन इच्छा विषयसम्बन्धं विनाप्यस्ति इत्यायाति। यतः ज्ञानस्य सविषयकत्वं न स्वाभाविकमिति किमर्थं भवता उक्तं? ज्ञानं विषयसम्बन्धं विनापि कदाचित् तिष्ठेत्, तत् निरूपयितुं खलु। तुल्यन्यायेन इच्छापि विषयसम्बन्धं विना तिष्ठेत् इत्यापत्तिः दीयते। न चैवं ज्ञानवत् विषयसम्बन्धं विनापि कदाचित् इच्छायाः सत्त्वापत्तिः इति वाच्यं। तत्र उच्यते सविषयत्वप्रयोजक उपाध्यपेक्षया अधिकसत्ताकत्वस्य तत्र प्रयोजकत्वात् इति। सविषयत्वप्रयोजक उपाध्यपेक्षया अधिकसत्ताकत्वस्य तत्र प्रयोजकत्वात्। तत्र इत्युक्ते कुत्र? विषयसम्बन्धं विनापि स्थितौ। विषयसम्बन्धं विनापि स्थितौ प्रयोजकं किम् इत्युक्ते सविषयकत्वप्रयोजक उपाध्यपेक्षया अधिकसत्ताकत्वं। ज्ञाने योजयितुं शक्यते। ज्ञानं विषयसम्बन्धं विनापि तिष्ठति। कुतः? ज्ञानस्य सविषयकत्वप्रयोजक उपाध्यपेक्षया अधिकसत्ताकत्वम् अस्ति। कथं? ज्ञानस्य सविषयकत्वप्रयोजक उपाधिः अविद्या इति स्वीकर्तव्यम्। ज्ञानस्य सविषयकत्वप्रयोजक उपाधिः अविद्या। ज्ञानशब्देन अत्र चिन्मात्रं ज्ञानम् उच्यते। तस्य सत्ता पारमार्थिकसत्ता।
अविद्यायाः सत्ता व्यावहारिकसत्ता इति कृत्वा ज्ञानस्य सविषयकत्वप्रयोजक उपाध्यपेक्षया अधिकसत्ताकत्वम् अस्ति, अविद्यापेक्षया अधिकसत्ताकत्वम् अस्ति इति कृत्वा ज्ञानं विषयसम्बन्धं विनापि तिष्ठति। परन्तु इच्छायाः एवं न, इच्छायाः सविषयकत्वप्रयोजक उपाधिः सविषयकज्ञानजन्यत्वं, ज्ञानजन्यत्वादेव खलु इच्छा सविषयिणी भवति। यद्विषयकं ज्ञानं तज्जन्या इच्छापि तद्विषयिणी इति कृत्वा ज्ञानस्य स्वजनकज्ञानस्य सविषयकत्वात् इच्छा सविषयिणी इति उच्यते। तत्र इच्छायाः या सत्ता व्यावहारिकसत्ता सा एव सत्ता इच्छायाः सविषयकत्वप्रयोजक उपाधेः सविषयकज्ञानजन्यत्वम् इच्छायां सविषयकत्वप्रयोजक उपाधिः, इच्छायां सविषयकज्ञानजन्यत्वम् इति अयं धर्मः अस्ति। तस्य धर्मस्य का सत्ता? व्यावहारिकसत्ता। इच्छायाः अपि सा एव सत्ता इति कृत्वा समन्वयो जातः, इच्छायाश्च तत्समानसत्ताकत्वात् इति। अनन्तरम् अग्रे न च त्वया मोक्षावस्थायाम् आत्मनः निर्विषयत्वाङ्गीकारात् आनंद अप्रकाशे तद अपुमर्थत्वं स्यात् इति वाच्यम्। मोक्षे यः आनन्दः सः पुरुषार्थो न स्यात्। किमर्थम् इत्युक्ते मोक्षावस्थायाम् आत्मनः निर्विषयत्वाङ्गीकारात्, ज्ञानस्य विषयो नास्ति आत्मा। मोक्षकालीनः यः आनन्दः सः आत्मस्वरूपः इति वक्तव्यम्। तर्हि आत्मस्वरूपभूतः आनन्दः ज्ञानस्य विषयो भवति वा? न भवति। यतः ज्ञानम् अन्यत् ज्ञानं तत्र नास्ति। तर्हि ज्ञानस्य विषयः आत्मा न भवति, तर्हि आनन्दोपि ज्ञानस्य विषयो न भवति। किमर्थम्? आत्मस्वरूप एव आनन्दः। तथा च आत्मस्वरूपभूतः आनन्दः मोक्षदशायां ज्ञानस्य विषयो न इति आगतम्। एवञ्च ज्ञातुं न शक्यते सः आनन्दः चेत् सः कथम् इच्छायाः विषयो भवति, कथं पुरुषार्थो भवति इति शङ्का। न च त्वया मोक्षावस्थायाम् आत्मनः निर्विषयत्वाङ्गीकारात् आनंद अप्रकाशे, आनंद अप्रकाशो नाम आनन्दस्य ज्ञान अविषयत्वे तद अपुमर्थत्वं स्यात्, तस्य आनन्दस्य पुरुषार्थत्वं न स्यात् इति वाच्यं। न च वाच्यं। कुतः? तदा हि आनंद एव प्रकाशो न तु आनन्दस्य प्रकाशः। एवञ्च ज्ञानविषयीभूतः आनन्दः पुरुषार्थः इति तु नास्ति। किं तर्हि वक्तव्यम्? उपलभ्यमान आनन्दः पुरुषार्थः इत्येव। उपलभ्यमानं सुखं पुरुषार्थः, तावदेव। उपलभ्यमानं सुखं पुरुषार्थः इत्येव वक्तव्यम्। अपरोक्षतया उपलभ्यमानम् इति च योजनीयम्। उपलभ्यमानम् इत्युक्ते प्रकाशमानम् इति पर्याप्तम्। उपलभ्यमानम् इत्युक्तेपि पुनः कर्मत्वम् आशङ्क्येत, तदपि मास्तु। अपरोक्षं सुखं पुरुषार्थः, तावदेव। किमपि न योजनीयम्। अपरोक्षं सुखं पुरुषार्थः इत्येव योजनीयम्। परिभाषायां स्ववृत्तितया इष्यमाणम् इति योजितम्। तदपि नापेक्ष्यते। वस्तुगत्या स्ववृत्तितया इष्यमाणम् इति योजने दोषो नास्ति। यतः पुरुषार्थविषये इच्छा यदा भवति तदा मम मोक्षो भवतु, मम आनन्दो भवतु इत्येव इच्छायाः आकारः। अहमेव आनन्दः स्याम् इति एका इच्छा, एवं रूपेण इच्छायाः आकारो न भवति। यतोहि मोक्षे इच्छा कदा भवति? मोक्षात् पूर्वं खलु भवति। मोक्षात् पूर्वम् अहम् इति पदार्थः अतिरिक्तः भासते। तस्यां दशायां मम मोक्षो भवतु इत्येव स्वारसिकी इच्छा, मम आनन्दो भवतु इत्येव इच्छा। एतावता मोक्षे मम आनन्दः इत्येवम् अनुभवो वर्तते इति न, परन्तु इच्छाकाले तथैव प्रतीयते। इदं न अत्यन्तम् अप्रसिद्धं। सुषुप्तिं वयम् इच्छामः। सुषुप्तिविषयिणी इच्छा कथं भवति? अहं स्वापं प्राप्स्यामि, मम स्वापे किमर्थं तव स्वापः इत्युक्ते स्वापे सुखं भवति इत्येव। सुखेन स्वप्तुम् इच्छामि। कस्य सुखं भवति? मम सुखं भवति। मम सुखं भवतु इत्येव स्वापम् इच्छति। स्वापे मम सुखमस्ति वा? मम सुखम् इति नास्ति, मम इति अंशः एव न भासते। किं तर्हि वर्तते? अपरोक्षं सुखमस्ति, तावदेव।
मम अंशः तत्र न भासते। तथापि इच्छादशायां मम इत्येव उल्लेखो भवति तावदेव। स्ववृत्तितया प्रतीतिकाले स्ववृत्तित्वेन प्रतीयमानत्वम् अपेक्षते इति नियमो नास्ति। यदि तथा नियमः स्यात् तर्हि सौषुप्तं सुखं कोऽपि न इच्छेत्। तत्र स्ववृत्तित्वेन अनुभवो नास्ति इति। अपरोक्षं सुखम् इति तु वक्तव्यं। किमर्थम् इत्युक्ते परोक्षं सुखमपि यदि पुरुषार्थः स्यात् तर्हि परकीयं सुखं स्वस्य पुरुषार्थः स्यात्। परकीयं सुखं परोक्षं तव सुखमस्ति इति मम ज्ञानं जायते, तेन मम कः पुरुषार्थः? कः पुरुषार्थः? कोऽपि नास्ति। अतः भवदीयसुखस्य मत्पुरुषार्थत्वं वारयितुं, भवदीयसुखे मत्पुरुषार्थत्वं वारयितुं किं कर्तव्यं? मद्वृत्तिसुखम् इति वक्तव्यमिति नास्ति। मद्वृत्तितया अनुभूयमानं सुखम् इत्युच्यमाने सौषुप्तसुखे अव्याप्तिः, तत् मद्वृत्तितया न अनुभूयते अनुभवकाले। तर्हि किं कर्तव्यम्? अपरोक्षं सुखम् इति वक्तव्यम्। अन्यदीयं सुखम् अपरोक्षं नास्ति, तावता तस्य वारणं जातम्। स्वस्य सुखं सर्वं यदा प्रतीयते अपरोक्षमेव प्रतीयते। अत एव स्मर्यमाणं सुखं न पुरुषार्थः। पूर्वम् अनुभूतं सुखम् इदानीं स्मर्यते, तत् न पुरुषार्थः। अनुभूयं अपरोक्षं सुखं पुरुषार्थः तावदेव। तत्र स्ववृत्तित्वम् इत्यादिकं तत्र नापेक्षते। तस्मात् मोक्षदशायामपि अपरोक्षं सुखमस्ति, अपरोक्षः आनन्दो वर्तते। आनन्दविषयक अपरोक्षं नास्ति चेदपि आनन्द एव अपरोक्षः वर्तते। इत्युक्ते कोऽर्थः? स्वप्रकाशज्ञानाभिन्नः आनन्दः इत्यर्थः। यथा सुषुप्तौ स्वप्रकाशज्ञानाभिन्नः आनन्दः पुरुषार्थः भवति। तस्मात् मोक्षस्य अपुरुषार्थत्व आशंका न कर्तव्या इति सः विषयः समाप्तः। प्रकाशत्वम् अर्थोपलक्षितप्रकाशत्वं वा तदा अस्त्येव इति न ज्ञानत्वहानिः इत्युक्तम् उक्तमेव। इतः परम् अन्या आशंका क्रियते। ननु ज्ञातुरभावात् तदा तन्न ज्ञानम् इति। मोक्षकाले एतावत्पर्यन्तं किं पृष्टं? ज्ञेयं नास्ति तस्मात् तन्न ज्ञानम् इत्युक्तम्। इदानीं ज्ञाता नास्ति तस्मात् तन्न ज्ञानम् इत्युच्यते। पुनः पुनः समानप्रश्नः तावदेव। ज्ञेयं विना कथं ज्ञानं भवति इति पृष्टं। तस्य समाधानम् उक्तम्। इदानीम् अन्यः प्रश्नः, ज्ञातारं विना कथं ज्ञानं भवति? तत् ज्ञानं ज्ञानम् इति कथं वक्तुं शक्यते? ज्ञाता अन्यो नास्ति खलु। अतः प्रश्नः। ननु तथापि ज्ञातुः अभावात् तदा, तदा इत्युक्ते मोक्षदशायां तत् न ज्ञानं। मोक्षदशायां यत् आत्मस्वरूपं भासते तत् ज्ञानं न। कुतः? ज्ञाता नास्ति। न हि भोक्तृहीना भुजिक्रिया भवति। भोक्ता नास्ति परन्तु भोजनक्रिया प्रवर्तते इति तु न शक्यते। तद्वत् तदानीम् उच्यते न च अनादित्वेन क्रियारूपत्वाभावात् अनपेक्षत्वम् इति वाच्यम् इति। पश्यन्तु, ज्ञातारं विना ज्ञानम् इति वक्तुं न शक्यते इति वदतः कः आशयः? ज्ञानम् इत्युक्ते काचन क्रिया खलु। क्रिया कारकं विना न भवति। ज्ञानम् इत्युक्ते क्रिया। जानाति इति क्रिया। कः जानाति इति वक्तव्यं। कर्तृकारकं करणकारकम् एतत् सर्वम् अपेक्षते। कारकं विना तस्याः क्रियात्वं न भवति। तस्मात् जानाति इत्यस्याः ज्ञानस्य क्रियात्वं वक्तव्यं चेत् कारकसम्बन्धः अपेक्षते, कर्तृकारकम् अपेक्षते। कर्तारं विना कथं तत् क्रिया भवति? तत्र उदाहरणम् उक्तं, भोक्तारं विना भोजनक्रिया इति वक्तुं न शक्यते यथा तथा इत्युक्तं। तदुपरि कोटिः इयं। का इयं कोटिः इत्युक्ते कारकं विनापि काचन क्रिया भवति। का क्रिया? अनादिभूता क्रिया। या तावत् जन्यक्रिया सा खलु कारकम् अपेक्षते। क्रिया जनकत्वं कारकत्वम् इति। तर्हि क्रियां प्रति जनकत्वरूपं कारकत्वं कारकं, क्रियां प्रति जनकं यत् कारकं तत् कदा अपेक्षते? क्रियायाः साधित्वे। इयं च क्रिया यद्यपि क्रिया भवति परन्तु अनादिः इति उच्यताम्। चैतन्यात्मकं यत् ज्ञानं तद् अनादिरूपा क्रिया। क्रिया क्रिया इति केवलं परिभाषा मात्रं। तत्र ज्ञाधातु बोध्यत्वात् क्रिया इत्युच्यते।
अत एव उक्तं न च अनादित्वेन क्रियारूपत्वं नास्ति इत्येव सत्यम् अनादित्वेन क्रियारूपत्वं नास्ति केवलं क्रिया अत एव मया उक्तं क्रिया इति पारिभाषिकं धातुपाठे वर्तते ज्ञा धातुः धातुगणः क्रियां खलु धातुः बोधयति इति कृत्वा क्रिया क्रिया इति पाणिनेः परिभाषा सा पाणिनिना क्रियापदम् इत्युच्यते पाणिनीये शास्त्रे इत्युक्ते तत्र कश्चन स्पन्दो वर्तते इति अर्थो नास्ति सर्वत्र अस्ति इत्यपि क्रिया तत्र कः स्पन्दः अस्ति अस्ति तावदेव एवञ्च सा क्रिया पारिभाषिकी पाणिनेः पारिभाषिकक्रियात्वव्यवहारः एवञ्च ज्ञानम् इत्यत्रापि तथा भवतु अनादित्वात् मुख्यक्रियात्वं तस्य नास्ति अतः कारकापेक्षा नास्ति इत्युच्यताम् इति न च वाच्यं तत्र उच्यते अनादेः तत्र अनादिपदार्थो भवतु अनादिपदार्थानामपि अन्यसापेक्षत्वं बहुत्र दृश्यते इति उच्यते अनादिपदार्थः इति कृत्वा अन्यापेक्षा न भवति वा भवति इति अनादित्वम् अस्ति परन्तु अन्यम् अपेक्षैव सम्भवति एवं रूपेण अनेके पदार्थाः प्रदर्श्यन्ते अनादेः प्रागभावस्य प्रतियोगिनी अपेक्षा अस्ति प्रागभावः अनादि परन्तु प्रतियोगी अपेक्षते एवं जातेर्व्यक्तौ जातिः अनादिः नैयायिकरीत्या उच्यते परन्तु व्यक्त्यपेक्षा अस्ति जीवब्रह्मविभागस्य धर्मिप्रतियोगिनोः जीवब्रह्मविभागः अनादिः तथा जीवेशयोर्भिदा इति उच्यते खलु जीवब्रह्मभेदः अनादिः परन्तु धर्मिप्रतियोगी अपेक्षा वर्तते अज्ञानस्य स्वाश्रयविषययोः अज्ञानस्य स्वाश्रयविषययोः अपेक्षा अस्ति अज्ञानम् अनादि परन्तु अज्ञानम् आश्रयं विषयं च अपेक्षते एवं ब्रह्मसत्तायाश्च कर्तर्यपेक्षा ब्रह्मसत्ता कर्तारम् अपेक्षते ब्रह्म अस्ति इति व्यवहारः अस्ति क्रियायाः कर्ता भवति ब्रह्म कर्तृ भवति ब्रह्म अत एव तत्र प्रथमा दृश्यते अतः अस्ति ब्रह्म इत्यत्र कर्तरि लकारः अतः प्रथमा दृश्यते एवं खलु वैयाकरणैः उच्यते कर्तुः तिङा अभिधाने सति प्रथमा भवति तद्वाचकपदात् प्रथमा भवति इति एवञ्च अस्ति ब्रह्म इति व्यवहारः प्रामाणिकव्यवहारः तत्र ब्रह्म इत्यत्र प्रथमा उपपादनीया चेत् ब्रह्मणः कर्तृत्वम् आख्यातेन अभिहितम् इति वक्तव्यं तर्हि ब्रह्मणः कर्तृत्वम् अस्ति इति अङ्गीकर्तव्यम् इति अयमाशयः एवञ्च एतादृशस्थले बहूनि स्थलानि उदाहृतानि अनेन किं ज्ञातम् अनादि इति कृत्वा अन्यापेक्षा नास्ति इति न एवञ्च ज्ञानम् इति पदार्थः अनादि भवतु तथापि अन्यापेक्षा अस्ति विषयापेक्षा अस्ति ज्ञातुः अपेक्षा अस्ति इति माध्वानां प्रश्नः अन्यथा अस्ति ब्रह्मेत्यादौ कर्तरि लकारो न स्यात् मया अर्थः उक्तः एवञ्च अतीतादिज्ञानस्य ईश्वरज्ञानस्य च उत्पत्त्यर्थम् अर्थानपेक्षत्वेपि तन्निरूप्यत्वदर्शनेन ज्ञानस्य ज्ञातृज्ञेयनिरूप्यत्वं स्वभावः इति वक्तव्यम् इति उत्पत्त्यर्थम् अपेक्षा मास्तु भोः अनादित्वात् यथा ईश्वरज्ञानं नैयायिकरीत्या अनादि नित्यं तस्य उत्पत्त्यर्थं कस्यापि अपेक्षा नास्ति यतः अनादित्वात् परन्तु विषयापेक्षा अस्ति खलु अस्ति एव तदेव उच्यते एवञ्च अतीतादिज्ञानस्य ईश्वरज्ञानस्य च उत्पत्त्यर्थम् अर्थानपेक्षत्वेपि अत्र उदाहरणद्वयम् उक्तम् अतीतादिज्ञानस्य इत्युक्ते अतीतविषयकं ज्ञानं स्मृतिरूपं ज्ञानम् इत्यर्थः स्मृतेः उत्पत्त्यर्थं विषयापेक्षा अस्ति वा नास्ति नष्टोपि विषयः इदानीं स्मर्यते यदि स्मृतेः उत्पत्त्यर्थं विषयापेक्षा स्यात् तर्हि इदानीं विद्यमान एव विषयः स्मर्तुं शक्यते इति आयाति तथा नास्ति नष्टोपि विषयः स्मर्यते अतः स्मृतेः उत्पत्त्यर्थं विषयापेक्षा नास्ति ईश्वरज्ञानस्य च उत्पत्त्यर्थं विषयापेक्षा नास्ति अर्थानपेक्षत्वेपि तन्निरूप्यत्वदर्शनेन विषयं विना निरूपयितुं न शक्यते विषयं विना निरूपयितुं न शक्यते इत्युक्ते विषयः कः इति नोच्यते चेत् ज्ञानस्य स्वरूपं निरूपयितुं वक्तुं न शक्यते
विषयाविषयक ज्ञानाविषयत्वं विषयम् अविषयीकृतं वित्य ज्ञानं ज्ञातुं न शक्यते इति विषयो न ज्ञायते परन्तु ज्ञानं ज्ञायते इति स्थितिर्न भवति इत्यर्थः विषयाविषयकस्य ज्ञानस्य विषयो न भवति ज्ञानम् इत्यर्थः इदमेव विषयनिरूप्यत्वं ज्ञानस्य इत्युच्यते तदुक्तं तन्निरूप्यत्वदर्शनेन ज्ञानस्य ज्ञातृज्ञेयनिरूप्यत्वं स्वभावः ज्ञातारं विना ज्ञेयं विना च ज्ञानम् इति पदार्थो निरूपयितुं न शक्यते अन्यथा इदमहं जानामि इत्यनुभवो न स्यात् इदम् अहं जानामि इदम् इति विषयः अहम् इति ज्ञाता एवम् अनुभवो न स्यात् ज्ञातुरर्थप्रकाशस्य ज्ञानत्वात् इति विवरणादिविरोधश्च स्यात् विवरणकारोऽपि इमं विषयम् अङ्गीकरोति इति पूर्वपक्षी कथयति विवरणकारेण किमुक्तं ज्ञातुरर्थप्रकाशस्य ज्ञानत्वात् इत्युक्तं ज्ञातुः कृते यः अर्थप्रकाशो भवति तदेव ज्ञानम् इत्युच्यते तदेव अस्माभिरपि उच्यते इति पूर्वपक्षी चोदयति इति चेत् न इदानीं खण्डनमारभ्यते जातेर्व्यक्तिनिरूप्यत्वेपि कदाचित् तदसम्बन्धवदुपपत्तेः इति इत्युक्ते खण्डनस्य आशयः सामान्यतः भवदुक्तं सम्यगेव तथैव लोके व्यवहारः सत्यं परन्तु सर्वथा सर्वत्र एवमेव इति नास्ति भवता अनेके दृष्टान्ताः प्रदर्शिताः खलु तत्रैव एकं व्यभिचारं प्रदर्शयामि इति जातिः व्यक्तिनिरूप्या इति भवता उच्यते जातिः व्यक्तिं विना न तिष्ठति परन्तु सामान्यतः जातेः स्वभावस्तथैव जातेः कः स्वभावः व्यक्तिमाश्रित्यैव तिष्ठति इति स्वभावः इति उच्यते परन्तु कदाचित् असम्बन्धवद् उपपत्तेः कदाचित् इत्युक्ते प्रलयकाले जातिः व्यक्तिं विना तिष्ठति इति नैयायिकाः स्वीकुर्वन्ति अन्यदपि भ्रमज्ञाने यदा शुक्तौ इदं पदार्थे रजतत्वं भासते तत्र रजतं नास्ति खलु रजतं विनापि रजतत्वं भासते एवमस्ति रजतं तत्र नास्ति अन्यत्र वर्तते अन्यत्र विद्यमाने रजते यत् रजतत्वं तदत्र भासते व्यक्तिं विनापि जातिः भासते इति इदानीं मया यदुक्तं तद् आपाततः अस्य अर्थविशेषः वक्तव्यः इदं सम्यक् न जातम् अस्य अर्थविशेषः ब्रह्मानन्दीये उक्तः परन्तु पङ्क्त्यर्थस्तु एवमेव जातेर्व्यक्तिनिरूप्यत्वेपि कदाचित् तदसम्बन्धवदुपपत्तेः इति कथमेवम् उपपद्यते इत्युक्ते सम्बन्धप्रयोजक उपाध्यपेक्षया अधिकसत्ताकत्वात् पूर्वमेव उक्तं ज्ञानस्य विषयसम्बन्धप्रयोजक उपाध्यपेक्षया ज्ञानम् अधिकसत्ताकम् इति निरूप्यते आत्मस्वरूपत्वात् तस्मात् तस्य विषयं विनापि स्थितिः निरूपयितुं शक्यते इति जातं परन्तु अत्र स्थितिविषये दृष्टान्तो नापेक्षते निरूपयितुं न शक्यते इत्यत्र दृष्टान्तः अपेक्षते इत्युक्ते जातिः व्यक्तिम् आश्रित्यैव तिष्ठति परन्तु कदाचित् प्रलयदशायां जातिः व्यक्तिं विनापि तिष्ठति इति नैयायिकानां स्थलं प्रदर्श्य उदाहरणम् उक्तं परन्तु एतेन अस्माकं प्रयोजनं नास्ति अस्माकं किम् अपेक्षते व्यक्तिं विना जातिः निरूपयितुं न शक्यते इति तिष्ठति न वा इति विचारो न ज्ञातुं शक्यते वा इति व्यक्तिर्न भासते जातिर्भासते एवं भवति वा इति अपेक्षते तदा एव अस्य उपयोगः जातेः व्यक्तिसम्बन्धः स्वाभाविकः तथापि व्यक्तिसम्बन्धं विनापि जातिर्भासते एतादृशं स्थलं निरूपणीयं तदा एव अस्माकम् अपेक्षितो दृष्टान्तः लभ्यते तच्च ब्रह्मानन्दीये निरूप्यते अनन्तरं वदिष्यामि अत एव ज्ञानस्य सज्ञेयत्वं सज्ञातृत्वं च न स्वाभाविकम् इति ज्ञानस्य सज्ञेयत्वं सज्ञातृत्वं च स्वाभाविकमेव न इति निरूप्यते स्वाभाविकमिति भवतः भ्रान्तिः वस्तुगत्या ज्ञानस्य सज्ञेयत्वम् इत्युक्ते ज्ञेयसहितत्वं ज्ञातृसहितत्वम् इत्येतद्वयमपि स्वाभाविकं न इति कथम् इति परीक्षा क्रियते तथा हि सज्ञेयत्वं तावत् किं नाम सज्ञेयत्वं प्रश्नः
ज्ञानस्य सज्ञेयत्वं नाम किम्? ज्ञेयजन्यत्वं वा ज्ञेयव्याप्यत्वं वा? ज्ञेयजन्यत्वं वा ज्ञेयव्याप्यत्वं वा इति प्रश्नः क्रियते। ज्ञेयव्याप्यत्वं नाम यत्र यत्र ज्ञानं तत्र तत्र ज्ञेयम् इति व्याप्तिः विवक्षिता वा, अथवा यद्यत् ज्ञानं तत्सर्वं ज्ञेयजन्यम् इति विवक्षितं वा? तत्र आद्यं पश्यामः। ज्ञेयजन्यत्वम् इति नाद्यः परोक्षज्ञाने ईश्वरज्ञाने च अभावात्। परोक्षज्ञानं न ज्ञेयजन्यं। किमर्थं? ज्ञेयं तत्र विनापि ज्ञानं जायते। परोक्षज्ञानं स्मृतिः अनुमितिः इत्यादिकम्। इयं यागशाला विनष्टवह्निमती इत्यनुमितिः। अनुमितेर्विषयः विनष्टवह्निः। विनष्टवह्निः विनष्टत्वादेव तत्र नास्ति, तत्र नास्त्येव। तस्मात् विनष्टवह्निजन्यत्वम् अनुमितेर्वक्तुं शक्यते वा? न शक्यते, विनष्टत्वादेव। अतः परोक्षज्ञानस्य विषयजन्यत्वं न वक्तव्यं। विषयः अस्ति चेदपि विषयजन्यो न इति। स्मृतिरपि तथैव। परोक्षज्ञानं न विषयजन्यं। यतोहि परोक्षज्ञानदशायां नियमेन तत्र विषयस्य स्थितिः निरूपयितुं न शक्यते। अत एव सज्ञेयत्वं ज्ञेयजन्यत्वं वा ज्ञेयव्याप्यत्वं वा नाद्यः परोक्षज्ञाने ईश्वरज्ञाने च अभावात्। ईश्वरज्ञानं नित्यं। नैयायिकं प्रति वदति ईश्वरज्ञानस्य नित्यत्वात् तस्य ज्ञेयजन्यत्वं नास्ति। तर्हि ज्ञेयव्याप्यत्वम् इति स्वीकुर्मः। तत्र खण्डयति नापि द्वितीयः ज्ञेयव्याप्यत्वं। ज्ञेयव्याप्यत्वं नाम किं? यत्र यत्र ज्ञानं तत्र तत्र ज्ञेयम् इति। कोऽर्थः? यत्र यत्र ज्ञानं तत्र तत्र ज्ञेयम् इति। इयं किं कालिकव्याप्तिः विवक्षिता वा अथवा दैशिकव्याप्तिर्विवक्षिता वा इति द्वेधा अपि चिन्तयितुं शक्यते। यदा यदा ज्ञानं तदा तदा विषयः इति कालिकव्याप्तिः, यत्र यत्र ज्ञानं तत्र तत्र विषयः इति दैशिकव्याप्तिः। अनयोर्मध्ये का भवता विवक्षिता इति पृष्ट्वा शोधयति। न द्वितीयः नापि द्वितीयः यदा ज्ञानं तदा अर्थः इति कालिकव्याप्तौ पूर्ववत् व्यभिचारात् इति। यदा ज्ञानं तदा अर्थः इत्युक्ते इदानीमेव व्यभिचारः उक्तः। यदा ज्ञानं परोक्षज्ञानं तदा अर्थो नास्ति। अर्थः अस्त्येव इति वक्तुं न शक्यते। कदाचित् स्यात् कदाचित् नास्ति। नष्टपदार्थविषयकं यदा ज्ञानं भवति तदा अर्थो नास्ति। एवञ्च यदा यदा ज्ञानं तदा अर्थः इति व्याप्तिः व्यभिचरिता। दैशिकव्याप्तिस्तु दूरनिरस्ता इव इति। दैशिकव्याप्तिस्तु दूरनिरस्ता। यत्र ज्ञानं तत्र अर्थः इत्युक्ते कथं? यत्र ज्ञानम् आत्मनि खलु ज्ञानं भवति, अर्थस्तु बहिर्भवति इति। केनचित् अन्येन सम्बन्धेन विषयता सम्बन्धेन इत्यादिकं न वक्तव्यम्। वृत्तिनियामकसम्बन्धः आलोचनीयः। यः कश्चन सम्बन्धः उच्यते चेत् सर्वोऽपि सर्वत्र वर्तते इति स्यात्, तथा न। यत्र ज्ञानं नाम वृत्तिनियामकसम्बन्धेन समवायेन ज्ञानं यत्र जायते तत्र एव अर्थः नियमोऽस्ति वा? कश्चित् अर्थः तत्र स्यात्। सुखादिज्ञानं तत्रैव जायते, आत्मन्येव अस्ति, सुखमपि तत्रैव अस्ति। परन्तु घटादिज्ञानं ज्ञानम् आत्मनि समवायेन जायते, घटस्तु बहिरस्ति। एवञ्च यत्र यत्र ज्ञानं तत्र अर्थः इति दैशिकव्याप्तिरपि नास्ति। दैशिकव्याप्तिस्तु दूरनिरस्तैव, दूरे त्यक्ता। न च तदुपरि शङ्कते, किञ्चित् सङ्कोचं कृत्वा। न च यदा पुनः कालिकव्याप्तिं स्वीकरोति। यदा अपरोक्षज्ञानं तदा अर्थः इति पश्यामः। यदा ज्ञानं तदा अर्थः इति न, यदा अपरोक्षज्ञानं तदा अर्थः। परोक्षज्ञानस्थले खलु भवता व्यभिचारः उक्तः। तद् त्यक्तुम् इदानीं यदा अपरोक्षज्ञानं तदा अर्थः, इयं व्याप्तिः सम्यक् वा इति न। यदा अपरोक्षज्ञानं तदा अर्थः इति कालिकव्याप्तौ नास्ति व्यभिचारः। तत्र व्यभिचारो नास्ति, यद्यपि व्याप्तिः सम्यगेव नास्ति व्यभिचारः, परन्तु अस्माकं क्लेशोऽपि नास्ति। यतः आत्मा च यत्साक्षात् अपरोक्षात् ब्रह्म इति श्रुतेः अपरोक्षज्ञानस्वरूपः इति तथा न। पूर्वपक्षी वदति यदा ज्ञानं तदा अर्थः इति व्याप्तिः भवता वारयितुं न शक्यते। अस्तु अङ्गीकरोमि इत्युच्यते वा? तथा न। अङ्गीक्रियते चेत् भवतः बाधकं प्रदर्शयामि। कथम्?
आत्मा अपरोक्षज्ञानस्वरूपः खलु भवन्मते। तर्हि यदा यदा अपरोक्षज्ञानस्वरूपः आत्मा तदा अर्थः इति अवश्यं वक्तव्यं। कुतः यदा यदा अपरोक्षज्ञानं तदा अर्थः इति व्याप्तिः सम्यक् अस्ति। आत्मा अपरोक्षज्ञानस्वरूपः, तर्हि यदा आत्मा अपरोक्षं मोक्षदशायां तदा अर्थः अर्थेन भवितव्यं किल। तस्मात् भवतां बाधकं जातम् इति पूर्वपक्षी पृच्छति। आत्मा च यत् साक्षात् अपरोक्षात् ब्रह्म इति श्रुतेः अपरोक्षज्ञानरूपः इति सोऽप्यर्थव्याप्त इति वाच्यम् इति। न च वाच्यं खण्डयति। ईश्वरज्ञाने योगिज्ञाने च व्यभिचारात्। ईश्वरज्ञानम् अपरोक्षं, यदा यदा ईश्वरज्ञानं तदा अर्थः इति नास्ति। ईश्वरस्य अतीत अनागतादिविषयकमपि अपरोक्षज्ञानं भवति, परन्तु अर्थो नास्ति। एवमेव योगिज्ञानेपि व्यभिचारः। योगिनस्तु अतीत अनागतविषये अपरोक्षज्ञानं भवति इति अङ्गीकृतम्। एवञ्च योगिनः ज्ञानम् अपरोक्षम्, अर्थो नास्ति। अर्थस्तु आगामि विषयः। अतीत अनागत विषये यदा योगिज्ञानं भवति ज्ञानं तु अपरोक्षं, परन्तु अर्थो नास्ति। अर्थो न यदि वा नष्टः अथवा न उत्पन्नः, एवं रीत्या भवति। तस्मात् इयमपि व्याप्तिः सम्यक् न। तदुक्तम् ईश्वरज्ञाने योगिज्ञाने च व्यभिचारात् इति। तर्हि इतोपि सङ्कोचं कुर्मः। यदा ऐन्द्रियकं ज्ञानं तदा अर्थः इति। इदं सम्यक् वा? इदं सम्यगेव। यदा ऐन्द्रियकं ज्ञानम्, इन्द्रियजन्यं ज्ञानं यदा भवति तदा अवश्यम् अर्थो भवत्येव। यतोहि इन्द्रियस्य सन्निकर्षाय अर्थः अपेक्षते, अन्यथा ऐन्द्रियकं ज्ञानं तत्तु न भवति। इन्द्रियस्य सन्निकर्षद्वारैव खलु करणत्वं, सन्निकर्षाय अर्थः अपेक्षते। तस्मात् यदा ऐन्द्रियकं ज्ञानं तदा अर्थः। इति तु व्याप्तिः सर्वसम्मता, तत्र सन्देहो नास्ति। परन्तु इयं व्याप्तिः अस्माकं बाधिका नास्ति। किमर्थम्? आत्मस्वरूपज्ञानं मोक्षदशायां तदा ऐन्द्रियकं ज्ञानं नास्ति। यदा ऐन्द्रियकं ज्ञानं तदा अर्थः इति खलु भवतां व्याप्तिः। अस्तु, समीचीना व्याप्तिः, परन्तु इयं व्याप्तिः इमां व्याप्तिमादाय अस्माकं सकाशे नागन्तव्यं। कुतः? मोक्षदशायां आत्मा अपरोक्षज्ञानं यदस्ति तदा ऐन्द्रियकज्ञानं वा? नास्ति। तर्हि अर्थेन भवितव्यम् इति नास्ति गतम्। यदा ऐन्द्रियकं ज्ञानं तदा अर्थः इति तु व्याप्तिः सर्वसम्मता। न च आत्मस्वरूपे ज्ञाने ऐन्द्रियकत्वमस्ति इति न तया विरोधः। सा व्याप्तिः अस्माकं विरोधिनी न भवति इति खण्डितं। तदुपरि ननु यदा अपरोक्षज्ञानं तदा अर्थः इति व्याप्त्यनभ्युपगमे, पूर्वपक्षी उपरि पृच्छति। यदा अपरोक्षज्ञानं तदा अर्थः इत्येका व्याप्ति पृष्टा खलु। तेन अस्माभिः खण्डितम् इयं व्याप्तिर्नास्ति, यतः ईश्वरज्ञाने योगिज्ञाने च व्यभिचारो भवति इति। तदा तदुपरि पृच्छति, तथा न। इयं व्याप्तिः भवता स्वीकर्तव्या। अनिर्वचनीयख्यातिवादिना भवता इयं व्याप्तिः स्वीकर्तव्या। यदा अपरोक्षज्ञानं तदा अर्थः इति इयं व्याप्तिः यदि भवता न स्वीक्रियते तर्हि अनिर्वचनीयख्यातिः समर्थयितुं न शक्यते। कथम् इत्युक्ते अनिर्वचनीयख्यातिवादः कः? भ्रमदशायां प्रातिभासिकं रजतम् उत्पद्यते इति कल्पितम्। उत्पद्यते इति किमर्थं कल्पनीयम् इत्युक्ते अन्यथा अपरोक्षज्ञानं न स्यादिति। यदा अपरोक्षज्ञानं तदा अर्थेन भवितव्यम् इति कृत्वा खलु तत्र रजतम् उत्पद्यते इति कल्पितं। यत्र अन्यत्र विद्यमानं रजतम् अत्र आनेतुं न शक्यते। पूर्वं च परं च तत्र रजतं नास्ति, तर्हि तत्काले उत्पद्यते इति कल्पनीयम्। अस्य कल्पकं किम् इत्युक्ते यदि तत्र रजतं न स्यात् तर्हि अपरोक्षप्रतीतिर्न स्यात् इति। तर्हि तव मनसि का व्याप्तिरस्ति? यदा यदा अपरोक्षज्ञानं तदा अर्थः। इमां व्याप्तिं नाङ्गीकरोषि यदि, तर्हि कथम् अनिर्वचनीयरजतोत्पत्तिः समर्थ्यते इति पृच्छति। ननु यदा अपरोक्षं ज्ञानं तदा अर्थः इति व्याप्त्यनभ्युपगमे इदं रजतमित्यादि इत्यपरोक्षज्ञानान्यथानुपपत्त्या अनिर्वचनीयरजतातिसिद्धिर्न स्यात्। अपरोक्षज्ञानान्यथानुपपत्त्या एव अनिर्वचनीयरजतोत्पत्तिः भवता कल्प्यते, तन्न स्यात्। अर्थं विनाप्यपरोक्षत्वोपपत्तिः
यदा अर्थं विनापि अपरोक्षत्वं भवतु इति स्यात् इति चेत् न। इदं रजतम् अहं जानामि इत्यनुसन्धीयमानं यत् ज्ञानविषयत्वं तस्य आश्रयान्तरानुपपत्या अनिर्वचनीयरजतसिद्धेर्वक्ष्यमाणत्वात् इति। इत्युक्ते भवता भ्रान्तं। किं भ्रान्तम् इत्युक्ते एवं न अनिर्वचनीयरजतकल्पनस्य बीजम् इदं न अपरोक्षत्वान्यथानुपपत्या रजतं कल्प्यते इत्येव न। किं तर्हि अन्येपि अनेके प्रकाराः तत्र कल्पकाः वर्तन्ते। इदं रजतमहं जानामि, इदम् इदमिति किं प्रदर्श्यते पुरोवर्ती पदार्थः। इदं रजतं जानामि इत्यनुव्यवसायः, भ्रमकालीन अनुव्यवसायः अयम्। अनुव्यवसायस्तु प्रमा खलु। इदं रजतमिति ज्ञानं भ्रमो भवतु, इदं रजतमित्यहं जानामि अयम् अनुव्यवसायः प्रमा खलु। तर्हि अनेन अनुव्यवसायेन यद् विषयीक्रियते तस्य याथार्थ्यं वक्तव्यं। याथार्थ्यं नाम याथार्थ्यमिति न, तत्र आश्रयो वक्तव्यः, विषयताश्रयः वक्तव्यः। तत्र के विषयाः भवन्ति? इदं पदार्थो विषयः अस्ति, इदं पदार्थ तादात्म्यं विषयः, इदं रजतं जानामि। तर्हि अनुव्यवसायीय विषयता कुत्र कुत्र अस्ति? इदं पदार्थे अस्ति, इदं पदार्थ तादात्म्ये अस्ति, रजतेप्यस्ति। तर्हि अनुव्यवसायीय विषयताश्रयः सर्वो अपेक्षते। अनुव्यवसायीया या रजतविषयता तस्याः विषयतायाः आश्रयः अपेक्षते, सः अपेक्षते। कः आश्रयः? रजतमेव आश्रयः इति वक्तव्यं। कुत्रत्यं रजतम्? आपणस्थं रजतम् आश्रयः इति वक्तुं न शक्यते। अतः इदं तादात्म्येन अनुभूयते। एवञ्च इदं तादात्म्येन अनुभूयमानं यत् रजतं तत् रजतम् आपणस्थरजतम् इति वक्तुं न शक्यते। इदं रजतम् अहं जानामि इत्येवम् अनुव्यवसाये इदं तादात्म्येन रजतं प्रतीयते। तर्हि अनुव्यवसायनिरूपिता या रजतनिष्ठा विषयता तस्याः विषयतायाः आश्रयः रजतम् इति वक्तव्यं। तत् कुत्रत्यं रजतम्? अन्यत्र विद्यमानं रजतं चेत् इदं तादात्म्येन नानुभूयेत। तस्मात् इदं तादात्म्येन अनुभूयमानरजतनिष्ठा एव सा विषयता वक्तव्या। तर्हि इदं तादात्म्येन रजतम् अपेक्षते, रजतत्वजातिमत् किञ्चित् अपेक्षते। तत् पूर्वं परञ्च तत्र नास्ति। तर्हि मध्यकाले उत्पद्यते इति कल्पनीयम्, उत्पादकसामग्री च कल्प्यते इति अस्माकं प्रक्रिया। तस्मात् अपरोक्षत्वं वा परोक्षत्वं वा इति तत्र विचारो नापेक्षते। इदं रजतमहं जानामि इत्यनुसन्धीयमानं यत् ज्ञानविषयत्वं तस्य आश्रयान्तरानुपपत्या, अवगतं वा? रजतज्ञानं भवति। इदं रजतज्ञानस्य विषयः कः? रजतं। विषयत्वं कुत्र अस्ति? रजते अस्ति। तस्य विषयत्वस्य आश्रयान्तरं नास्ति, अन्यः कोऽपि विषयः आश्रयः इति वक्तुं न शक्यते। अतः रजतसिद्धेर्वक्ष्यमाणत्वात्। अत एव परोक्षस्थलेपि अनिर्वचनीयार्थसिद्धिः, परोक्षभ्रमस्थलेपि अनिर्वचनीयोत्पत्तिः अन्यथा कथं समर्थ्यते? अपरोक्षत्वान्यथानुपत्या एव अनिर्वचनीयरजतोत्पत्तिर्यदि कल्प्येत तर्हि परोक्षभ्रमस्थले अनिर्वचनीयपदार्थोत्पत्तिर्न स्यात्। तस्मात् परोक्षस्थलसाधारण्येन यदा अनिर्वचनीयख्यातिः निरूपणीया तस्मात् इत्थमेव निरूपणीया इति वक्ष्यते इति उक्तम्। अनिर्वचनीयख्यात्युपपत्तिः इति प्रकरणम् अग्रे अस्ति, तत्र अस्य निरूपणं भवति। अन्यापरोक्षत्वेन वा जन्यापरोक्षत्वेन वा अर्थव्याप्तता इत्युक्ते भवता काचन व्याप्तिर्वक्तव्या चेत् एवं वक्तव्यं। यद् ऐन्द्रियकं ज्ञानं यत्र यदा ऐन्द्रियकं ज्ञानं तदा अर्थः इति उच्यताम्। अथवा यदा जन्यापरोक्षज्ञानं तत्र अर्थः तदा अर्थः इति उच्यताम्। जन्य अपरोक्षज्ञानं यत्र यदा तदा अर्थः, एवं व्याप्तिरुच्यताम्। सा व्याप्तिः अस्माकं बाधिका नास्ति, यतोहि मोक्षस्वरूपकालीनं यत् आत्मज्ञानं तद् जन्यं न, अपरोक्षं भवति परन्तु जन्यं न। तस्मात् तदानीम् अर्थेन भवितव्यम् इति तु नास्ति। जन्यापरोक्षत्वेन वा अर्थव्याप्तता आर्षज्ञानस्य अपरोक्षत्वानभ्युपगमात् इति। आर्षज्ञानं योगिज्ञानम् अपरोक्षम् इति मास्तु।
इत्युक्ते कः क्लेशो भवति योगिज्ञाने व्यभिचारः इति योगिज्ञानं जन्यं भवति योगशक्त्या जन्यं परन्तु अतीत अनागतविषयकम् अपरोक्षज्ञानं तस्य भवति अर्थो नास्ति इति आयाति खलु इत्युक्ते तत्र चिन्ता नास्ति अतीत अनागतविषये योगिनः ज्ञानम् अपरोक्षं न इति उच्यतां तत्र अस्माकं क्लेशो नास्ति वर्तमाने विषये योगिनः ज्ञानम् अपरोक्षम् अतीते अनागते च विषये योगिनः ज्ञानं भवति परन्तु अपरोक्षं न परोक्षम् इत्येव अस्तु एवञ्च तथा स्वीकारे अस्माकं विरोधो नास्ति तथा च न अनिर्वचनीय रजत सिद्ध्युपपत्तिः अनिर्वचनीय रजत सिद्ध्यनुपपत्तिः नास्ति इति जातम् अद्य न समापयितुं शक्यते श्वः एव समापयामः स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते